ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र शैशिकेषु तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे आदौ अस्माभिः तावत् सूत्रं पठितम् आश्वयुज्यावुञ् इति। नाम तत्र आश्वयुजि इत्यस्मात् शब्दात् उञ् इति प्रत्ययः भवति। स च अयं च उञ् ठञः अपवादः भवति। तत्र आश्वयुज्याम् उक्ताः माषाः आश्वयुजकाः माषाः भवन्ति इति उदाहरणं तत्र अस्माभिः दृष्टं। ततः परं तत्र अग्रिमं सूत्रं पठितं ग्रीष्मवसन्तादन्यतरस्याम् इति। तेन ग्रीष्म इति शब्दात् वसन्त इति शब्दात् च तत्र उक्तम् इत्यस्मिन् अर्थे तत्र उञ् इति प्रत्ययः भवति, विकल्पेन भवति, पक्षे अण् इति प्रत्ययः भवति। अतः ग्रैष्मकं ग्रैष्मं वासन्तकं वासन्तम् इति उदाहरणानि अस्माभिः विकल्पेन तत्र साधितानि। ततः सूत्रं पठितं देयमृणे इति। कालवाचकात् शब्दात् तत्र देयं ऋणम् इत्यस्मिन् अर्थे तत्र यथाविहितं प्रत्ययाः भवन्ति। अतः मासे देयं ऋणं मासिकम् इति रूपं तत्र सिद्धं भवति। तच्च अस्माभिः साधितं। ततः परं कलाप्यश्वत्थयववसाद्वुन् इति सूत्रं पठितं। तत्र यस्मिन् काले मयूराः कलापिनः भवन्ति सः कालः अपि उपचारात् कलापी इति भवति। तत्र देयं ऋणं कलापकम् इति भवति। ततश्च अश्वत्थस्य फलम् अश्वत्थः एव भवति। तद्युक्तः कलापः अपि तद्युक्तः कालः अपि अश्वत्थः भवति। यस्मिन् काले अश्वत्थाः फलन्ति तत्र यद्देयं ऋणं भवति तद् अश्वत्थकं भवति इति द्वितीयम् उदाहरणं पठितं। प्रथमं किं कलापकं, द्वितीयं किम् अश्वत्थकम्। अपि च यस्मिन् काले यवबुसम् उत्पद्यते तत्काले तस्मिन् काले देयं ऋणं यद्भवति तद् यवबुसम् इति भवति इति तृतीयम् उदाहरणं क्रमशः अस्य सूत्रस्य अस्माभिः पठितम्। तदनन्तरं ग्रीष्मावरसमाद्वुञ् इति सूत्रं पठितं। शब्दात् अवरसमा इति शब्दात् च देयं ऋणे इत्यस्मिन् अर्थे उञ् इति प्रत्ययो भवति। ग्रीष्मे देयं ऋणं ग्रैष्मकम्, अवरसमासु देयं ऋणम् आवरसमकम् इति भवति इति च अस्माभिः तत्र पठितं। ततः परं सूत्रं पठितं संवत्सराग्रहायणीभ्यां ठञ्च इति। नाम तत्र संवत्सरशब्दात् आग्रहायणी इति शब्दात् च देयं ऋणे इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति इति तत्र दृष्टम्। एवं खलु। अतः तत्र क्रमशः सांवत्सरिकं सांवत्सरकं चकारेण तत्र पक्षे अण अपि भवति इति। आग्रहायणिकम् आग्रहायणकम् अण वुञ् मुञ् ठञ् अपि च वुञ् ठञ सांवत्सरिकम् आग्रहायणिकम् इति रूपं सिद्ध्यति। वुञ सांवत्सरकम् आग्रहायणकम् इति रूपद्वयं सिद्ध्यति। समीचीनम्। ततश्च तत्र सूत्रम् अस्माभिः पठितं व्याहृतिमृगः इति। तस्य अर्थः कालवाचिनः सप्तम्यन्तात् शब्दायते इत्यर्थे अणादयः स्युः इति अर्थः पठितः।
यः व्याहरति सः मृगः यदि भवति तर्हि सः मृगश्चेत् इति तत्र मूले उक्तम्। अतः निशायां व्याहरति मृगः नैशिकः मृगः अथवा नैषः मृगः अथवा नैशिको मृगः भवति इति पठितम्। ततः परं तदस्य सोढम् इति सूत्रं पठितम्। तत्र कालात् इत्यनुवर्तते। तत्र उदाहरणं दृष्टं। निशा सहचरितम् अध्ययनमपि निशा एव भवति। तत्सोढम् अस्य नैशिकः अथवा नैषः नाम निशायां चरितं यद् अध्ययनं तद् सोढं नाम अभ्यस्तं वर्तते यस्य, निशायामेव पठितुं यस्य अभ्यासः वर्तते। एवं खलु निशायां जागरणम् इत्यादिकं सर्वं सहते यः, सः नैशिकः अथवा नैषः छात्रः भवति इति। इदं सूत्रं गतपाठस्य अन्ते पठितम् अस्माभिः। समीचीनम्। एतावान् विषयः तद्धितेषु शैशिकप्रकरणस्यास्य 12 पाठे गतपाठे अस्माभिः पठितः। अधुना तावत् प्रकरणस्यास्य 23 पाठः आरब्धः भवति। अस्मिंश्च 23 पाठे अस्माभिः अग्रिमं सूत्रम् अत्र पठनीयं वर्तते। अग्रिमं च सूत्रं भवति एवं। तत्र भवः इति सूत्रस्य पदपरिचयः प्राप्तव्यः। तत्र प्रथमं पदं भवति तत्र, अव्ययं भवति, त्रल् प्रत्ययान्तं भवति। सप्तम्यास्त्रल् इत्यनेन त्रल् इति विधीयते। तत्र द्वितीयं पदं भवः इति प्रथमान्तं पदं भवति, प्रथमविभक्तेः एकवचनान्तं भवति। ततः तत्र किं किम् अनुवर्तते इति द्रष्टव्यं। प्रत्ययः, परश्च, ज्ञाप्रातिपदिकात् तद्धिताः, प्रागिव्यतोण् इति उत्सर्गोऽपि अनुवर्तते। यतः विशेषविधानेन अत्र प्रत्ययः नोच्यमानः वर्तते, अतः उत्सर्गः स्मर्तव्यः। तेन दीव्यति घनति जितं, तेन दीव्यति घनति जयति जितम् इत्यतः पूर्वं सम्यक्। समर्थानां प्रथमाद्वा शेषे इत्यादिकं सर्वमपि अत्र लभ्यते। व्याख्यातारमनुसरामः। किं कथयति? कथयति कालादिति निवृत्तं, नाम कालादित्यस्य तु निवृत्तिरभूत्। सम्यक्। कथयति अस्मिन् अर्थे, नाम तत्र भवः इत्यस्मिन् अर्थे, तत्र भवति, तत्र भवः नाम तत्र भवति यः सः सः भवः भवति इति भवः। अस्मिन् अर्थे नाम तत्र भवः इत्यस्मिन् अर्थे सप्तम्यन्तात्, सप्तम्यन्तात् इति अर्थः कुतः लभ्यते? तत्र, यतः सप्तम्याः त्रल् विधीयते, सप्तम्यर्थे त्रल् विधीयते, अतः सप्तम्यन्तात् इति अर्थः लभ्यते। यथा विहितं प्रत्ययाः स्युः इति अर्थः। सम्यक्। अग्रे उच्यते भवनं सत्ता। नाम तत्र भवः, भवः नाम भवनं, भवनं नाम सत्ता इति उच्यते। जननम् उत्पत्तिरिति भेदः। जननं तु उत्पत्तिः भवति, नाम अयं भेदः वर्तते भवनजननयोः मध्ये, भवनजननयोः मध्ये अयं भेदः। भवनं सत्ता अर्थात् कस्यचित् विद्यमानता, जननं तु उत्पत्तिः। नाम प्रकृतजननार्थं तत्र मा स्वीकुर्वन्तु इति तु न कथयन्नस्ति व्याख्याता, यतः भूधातोः जननम् इत्यपि अर्थः भवति। यागात् स्वर्गः प्रभवति अथवा स्वर्गो भवति, तत्र स्वर्गः उत्पद्यते, स्वर्गः उत्पन्नः भवति, अथवा स्वर्गसुखम् उत्पन्नः
उत्पन्नं भवति इति तिङन्ताधिकारे अस्माभिः श्रोष्यते, तत्र मूले एव वक्ष्यते। धातूनाम् अनेकार्थप्रसङ्गकथनवेलायां कथयिष्यति। अतः जननम् इत्यर्थः प्रकृतेन स्वीकर्तव्यः इति न कथयति, परन्तु भेदं ज्ञापयति। नाम भवनं सत्ता भवति, जननम् उत्पत्तिः इति भेदः वर्तते। अयम् उभयविधोऽपि अर्थः भूधातोः स्वीक्रियते, यस्मात् भवः इति निर्मितः अस्ति अच् प्रत्ययसंयोगेन। भवतु उदाहरणानि पश्यामः। उदाह्रियते स्रौघ्न इति। मूले पश्यन्तु। सृघ्ने भव, सृघ्नः नाम तत्र देशविशेषः। सृघ्ने भवः स्रौघ्नः कथयति। औत्सर्गिकः अण, नाम सृघ्नशब्दात् विशेषेण कोऽपि प्रत्ययः न विहितः इति कृत्वा औत्सर्गिकः अण एव तत्र भवः इत्यनेन भवति। प्राग्दीव्यतोण इति यः उत्सर्गः पूर्वं निश्चितः वर्तते, तदनुसारम्। ततः राष्ट्रियः इति। राष्ट्रे भवः राष्ट्रियः। सम्यक्। तत्र तु राष्ट्रशब्दात् विशेषेण प्रत्ययः उक्तः अस्ति, अतः उत्सर्गः तत्र न प्रवर्त्स्यति। तत्र राष्ट्रावारपारात् घखौ इत्यनेन सूत्रेण घप् प्रत्ययः। घप् प्रत्यये सति यथा पूर्वं साधितः बहुषु अर्थेषु राष्ट्रियः इति प्रयोगः, तद्वदत्रापि तत्र भवः इति शैषिकः अर्थः अस्ति तावदेव, भिन्नः अर्थः अस्ति तावदेव। एवमेव अन्याः याः प्रकृतयः पठिताः, ताभ्यश्च अन्ये ये प्रत्ययाः पठिताः, तेभ्यः तत्र भवः इत्यस्मिन् अर्थे अपि शैषिकः अयं, तत्र भवः इति शैषिके अर्थे अपि यथाविहितं प्रत्ययाः ज्ञेयाः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। समीचीनम्। इदानीम् अग्रे सूत्रम् आरभ्यते। अग्रिमं दिगादिभ्यो यत् इति। सूत्रे द्वे पदे स्तः। दिगादिभ्यः इति एकं पदं, यत् इति पदान्तरं। दिगादिभ्यः इत्यत्र पञ्चमी विभक्तिः भवति, बहुवचनं च भवति। यत् इत्यत्र तु प्रथमा विभक्तिरेव वर्तते। सम्यक्। तत्र दिक् आदौ येषां ते दिगादयः, एवं खलु विग्रहः कर्तव्यः। अर्थात् केचन शब्दाः वर्तन्ते अथवा कश्चन शब्दसमूहः वर्तते यस्य शब्दः आद्यः दिश् इति वर्तते अथवा दिक् इति वर्तते। दिक् इत्यत्र दिश् इति मूलशब्दः भवति, शकारान्तः। प्रकृतसूत्रं प्रति प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इति, अपि च तत्र भवः इत्यपि अर्थः अत्र अनुवर्तते। समीचीनम्। अतः एतत् सर्वम् अनुवृत्त्यादिकं दृष्ट्वा ततः सूत्रार्थः अस्माभिः कर्तव्यः। मूले तु नोक्तः, व्याख्यात्रा किमुच्यते तत् पश्यामः। आम्, भवः इत्यर्थे एषः भवः इत्येव कथयन् अस्ति। कुतः तत्र इति न वा? भवः इत्यर्थे प्रायः तत्र भवः इत्यपि वक्तव्यं। तत्र भवः इत्यस्मिन् अर्थे एभ्यः शब्देभ्यः इति अर्थः अत्र ग्राह्यः। अस्तु, व्याख्याता कथयति भवः इत्यर्थे सप्तम्यन्तेभ्यः इति शेषः। नाम अतएव सप्तम्यन्तेभ्यः इति अर्थः कुतः आगच्छति? तत्र इत्यपि ग्राह्यम् इत्यर्थः। सम्यक्। तर्हि उदाहरणेषु प्रवेशात् प्राक् अस्माकं परम्परानुसारं दिगादिगणम् एकवारं पठामः। तत्र के शब्दाः अन्तर्भवन्ति इति चेत् अहं पठामि, भवन्तः शृण्वन्तु। दिश् वर्ग पूग गण पक्ष धाय्य
मित्र मेधा अंतरा पथिन रहस अलीका उखा अली साक्षिन देश आदि अंत मुख जघन मेघ यूथ। ततः एकं सूत्रमपि वर्तते गणसूत्रम् उदकात् संज्ञायां तदनन्तरं ज्ञाय न्याय वंश वेश काल आकाश एतावन्तः शब्दाः अस्मिन् दिगादिगणे पठिताः वर्तन्ते। ग्रन्थकारेण तु कतिपयान्येव उदाहरणानि प्रकृते प्रस्तुतानि। तत्र दिश्यं वर्ग्यम् इति उदाहरणद्वयमेव दत्तवान्। पश्यन्तु, दिशि भवम् इति विग्रहः भवति। व्याख्याता कथयति दिशि भवम् इत्यर्थः नाम दिशि भवम् इत्यस्मिन् अर्थे दिश् इति सप्तम्यन्तात् तत्र अयं प्रत्ययः कः? यत् इति प्रत्ययः, दिगादिभ्यो यत् इति। अतः दिश य दिश्य सु अं पूर्वरूपादिकं विधाय दिश्यम् इति रूपं सिद्धं भवति। वर्ग्यं वर्गशब्दोऽपि तत्र अस्ति खलु, द्वितीयः एव शब्दः वर्तते दिगादिगणे पठितः वर्ग इति शब्दः। अतः वर्गे भवं वर्गशब्दात् यत् प्रत्ययः सप्तम्यन्तात् वर्ग य यस्येति चैत्यनेन वर्ग इत्यत्र अकारस्य लोपः वर्ग य वर्ग्य सु अं पूर्वरूपादिकं विधाय वर्ग्यम् इति सिद्ध्यति। एवम् अन्यान् अपि शब्दान् आदाय तत्र वयं रूपाणि निर्मातुं शक्नुमः। गणे भवं गण्यं, पक्षे भवं पक्ष्यं, धायं मित्र्यं, मेध्यम्, अन्तर्यं, पथ्यम्। एकः शब्दः अस्ति, देशशब्दोऽपि अस्ति, देशे भवः देश्यः, एवं खलु। मुखे भवः मुख्यः, यूथे भवः युथ्यः, न्याये भवः न्याय्यः, आकाशे भवः आकाश्यः। अन्यानि अपि रूपाणि अत्र साधयितुं शक्यन्ते बहुधा। ततः अग्रे सूत्रान्तरम् अस्माभिः पठ्यते। दिगादिभ्यो यत् अत्र तु एतावानेव विशेषः। अग्रिमं सूत्रं वर्तते शरीरावयवाच्च इति। प्रकृतसूत्रे द्वे पदे स्तः। शरीरावयवात् इति एकं पदं सप्तमी विभक्तेः एकवचनान्तं भवति। क्षन्तव्यः, पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। शरीरस्य अवयवः शरीरावयवः, एवं तत्र विग्रहः ज्ञेयः शरीरावयवात् इत्यत्रापि। ततः तत्र भवः इति सूत्रमत्र अनुवर्तते। दिगादिभ्यो यत् इति इत्यतः यत् इत्यपि अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे एतत् सर्वमपि अत्र लभ्यते। व्याख्याता कथयति भव इत्यर्थे सप्तम्यन्तेभ्य इति शेषः नाम शरीरावयववाचक शब्दः यदि कोऽपि वर्तते, कीदृशः? सप्तम्यन्तः। तस्मात् तत्र भवः इत्यस्मिन् अर्थे यत् इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। तर्हि प्रकृते इदानीम् उदाहरणे अस्माभिः प्रवेष्टव्यं वर्तते। किमुदाहृतं? दन्त्यम्, एवं खलु। कथं विग्रहः? कथयति दन्ते भवम्। तर्हि दन्ते भवम् इति विग्रहे सति सप्तम्यन्तात् दन्त इति शब्दात् यत् प्रत्ययः शरीरावयवाच्च इत्यनेन, अथवा दन्तेषु भवम् इत्यपि वक्तुं शक्नुमः। किं मलादिकम् अथवा रोगादिकं किमपि।
कथय यस्य चेति इकारलोपः नाम दन्तय इत्यवस्थायाम् इत्यकारलोपः अकारलोपे सति दन्तु य दन्त्य सुअं दन्त्यम् इति सिद्ध्यति इत्यर्थः। एवमेव कण्ठ्यम् इत्यस्ति अग्रे कण्ठे भवं कण्ठ्यं तर्हि कण्ठ इति शब्दात् यति सति कण्ठ्यम् इति रूपम् अपि भवति सिद्धम्। समीचीनम्। ततः एतदुदाहरणद्वयम् अत्र प्रवृत्तम्। एवम् अन्यानि अपि शरीरस्य अव्ययानि स्वीकृत्य आदाय मूर्धन्यं मुख्यं तालव्यम् औष्ठ्यं कर्ण्यम् इत्यादीनि उरस्यम् इत्यादीनि उदाहरणानि अपि साधयितुं शक्यन्ते। भवतु इदानीम् अग्रे ग्रन्थकारः उभयपदवृद्धिविधायकं सूत्रं प्रति प्रविशन्नस्ति। तच्च सूत्रं सप्तमाध्यायस्य तृतीयपादस्थम्। अतः तद् इदानीं वयं पठिष्यामः। सूत्रं वर्तते प्राचान्नगरान्ते इति। समीचीनम्। सप्तमाध्यायस्य द्वितीयपादस्य चतुर्विंशं सूत्रमिदं भवति। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। प्राचाम् इति प्राञ्च इति शब्दस्य षष्ठीविभक्तेः बहुवचनान्तं रूपं भवति। नगरान्ते इति सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र तत्सूत्रात् पूर्वं सूत्रं पठ्यते हृदभगसिन्ध्वन्ते पूर्वपदस्य च। तस्मात् सूत्रात् पूर्वपदस्य इत्यस्य अनुवर्तनं भवति। ततः तद्धितेष्वचामावेः इत्यस्मात् सूत्रात् एतत् समग्रमपि सूत्रम् अनुवर्तते। मृजेर्वृद्धिः इत्यतः वृद्धिः इत्यनुवर्तते। अचुण्यनिति इति समग्रमपि सूत्रम् अनुवर्तते। किति च इत्यस्मात् किति अनुवर्तते। उत्तरपदस्य इत्यस्य अधिकारः वर्तते। अङ्गस्य इत्यस्यापि च अधिकारः वर्तते। सूत्रार्थं प्रति गच्छामः। व्याख्यातारम् आदौ पश्यामः। कथयति अङ्गस्य इत्यधिकृतं नगरान्ते इति किं कथयति अङ्गस्य इत्यधिकृतं नगरान्ते इति सप्तम्यनुरोधेन सप्तम्या विपरिणम्यते इति। अङ्गस्य इति यद् अधिकृतं वर्तते खलु तन्नगरान्ते इति सूत्रे सप्तमी खलु श्रूयते प्राचान् नगरान्ते। अतः सप्तम्यनुरोधेन नाम सप्तम्याः अपेक्षा प्रकृते सूत्रे वर्तते। सप्तमी श्रूयते इति कृत्वा सप्तम्या विपरिणम्यते नाम अङ्गस्य इति षष्ठ्यन्तम् अधिकारसूत्रं प्रकृते सप्तम्यन्ततया विपरिणमय्य लभ्यते। एवम् अत्र अर्थः। अग्रे कथयति उत्तरपदस्य इत्यधिकृतं तदुक्तमेव। हृद्भगसिन्ध्वन्ते पूर्वपदस्य इति सूत्रात् पूर्वस्य इत्यनुवर्तते तदपि उक्तमेव। सम्यक्। तत्र अग्रे कथयति व्याख्याता। किं कथयति तदयमर्थः नाम सूत्रार्थं कथयति। यद्यपि सूत्रार्थः मूलेपि उक्तः वर्तते परन्तु सरलीकृत्य कथयन् अस्ति। किं प्राचां यन्नगरं तदन्ते अङ्गे नाम प्राचां यन्नगरं तदन्ते अङ्गे पूर्वपदस्य उत्तरपदस्य च अचाम् आदेः अचः वृद्धिः स्यात् ङिति किति च तद्धिते इति। एवं खलु अर्थात् पूर्वपदस्य आदिः यः अच् तस्यापि उत्तरपदस्य आदिः यः अच् तस्यापि वृद्धिः विधीयते। एषा उच्यते उभयपदवृद्धिः अथवा उभयपदादिवृद्धिः इत्युच्यते। अस्माभिः बहुत्र अथवा सामान्यतया
तत्र पूर्वपदादिवृद्धिः पठ्यते, क्वचित् उत्तरपदादिवृद्धिः पठिता। एषा उभयपदादिवृद्धिः वर्तते अथवा उभयपदवृद्धिः वर्तते इति वक्तव्यम्। समीचीनं। मूले पश्यन्तु सूत्रार्थं तदेव। प्राचां देशे नगरान्ते अङ्गे। नाम प्राचां नाम तत्र प्राच्यदेशे तादृशम् अङ्गमपेक्षितं, नाम प्राच्यदेशार्थे गम्यमाने तादृशम् अङ्गम् अपेक्षितं यस्य उत्तरपदं नगरान्तं भवतु, नगरशब्दान्तं भवतु। एवं खलु? नाम उत्तरपदं नगरशब्दः तत्र उत्तरपदत्वेन स्यात् इति। समीचीनं। तदा पूर्वपदस्यापि पूर्वपदं यत्किमपि भवतु, पूर्वपदस्य आद्यस्य अचः उत्तरपदस्य च आद्यस्य अचः वृद्धिः भवति। ङिति णिति किति च तद्धिते परतः इति सूत्रार्थः। तदेव मूले उक्तं प्राचां देशे नगरान्ते अङ्गे पूर्वपदस्योत्तरपदस्य चाचाम्, अर्थात् पूर्वपदस्य उत्तरपदस्य च अचाम् आदेः अचः वृद्धिः भवति। कदा? ङिति णिति किति च। यदा ङित् णित् अथवा कित् प्रत्ययः परतः भवति तदा इति सूत्रार्थः। मूले उदाहरणं दत्तं सुह्मनगरे भवः सौह्मनागरः इति। एवं खलु? व्याख्याता कथयति सुह्मनगरमिति पुण्ड्रनगरमिति च प्राग्देशस्य पूर्वान्तावधिः, नाम प्राग्देशो यः वर्तते तस्य पूर्वान्तावधिः भवति एषः। कः? सुह्मनगरमिति पुण्ड्रनगरम् इति च कथयति इति उक्त्वा, आं तर्हि उदाहरणं किं साधनीयं? सुह्मनगरे भवः सौह्मनागरः इति उदाहरणं साधनीयं वर्तते। तर्हि सुह्मनगरे भवः इत्यस्मिन् अर्थे तत्र भवः इत्यस्मिन् इत्यनेन सूत्रेण औत्सर्गिकः अण विधीयते। एवं खलु? अतः सुह्मनगर अण इत्यवस्थायां तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः प्राप्ता, परन्तु प्रकृते प्राचां नगरान्ते इत्यनेन सूत्रेण उभयपदादिवृद्धिः भवति। नाम पूर्वपदादिवृद्धिरपि भवति, उत्तरपदादिवृद्धिरपि भवति। पूर्वपदं वर्तते सुह्म, तस्य आद्यः अच उ, सः औ इति रूपेण परिवर्तितः भवति। उत्तरपदं नगर इति वर्तते, तस्य च आद्यः अच वर्तते आ इति, क्षन्तव्यः अ इति। स च अ अपि वृद्धिवर्णत्वेन परिवर्तितः भवति। अतः सौह्मनागरः, सौह्मनागर इति भवति सुप्रत्ययः, सुप्रत्यये सति सौह्मनागरः इति रूपं सिद्धं भवति। एवमेव पौण्ड्रनागरः, पुण्ड्रनगरे भवः, नाम पुण्ड्रनगरं किमपि वर्तते तस्मिन् यः भवति सः पौण्ड्रनागरः। तत्र पुण्ड्रनगर इति सप्तम्यन्तात् आदौ तत्र भवः इत्यस्मिन् अर्थे अणप्रत्ययः भवति, अणिसति णिति परतः, स च तद्धितसंज्ञकः। अत्र उभयपदादिवृद्धिः भवति। पुण्ड्र इत्यस्य आद्यः अचयः उकारः तस्यापि वृद्धिः भवति, अपि च नगर इत्यत्र यः अकारः तस्यापि वृद्धिः भवति। अतः आ इति रूपेण सः श्रूयते। अतः पौण्ड्रनागर इत्यस्मात् सुप्रत्यये सति पौण्ड्रनागरः इति उदाहरणं सिद्धं भवति इति। समीचीनं। ततः तत्र उदाहरणद्वयम् उपस्थापितं। ततः प्रत्युदाहरणानि कानिचन इदानीं चर्च्यमानानि वर्तन्ते। पृच्छति मूले किं? प्राचां किं मद्रनगरम् उदक्षु तत्र भवो माद्रनगरः
व्याख्याता कथयति मद्रनगरम् उदक्षु उदक्षु इति उदक्षु इत्यस्य अर्थं कथयति उदञ्च इति शब्दस्य सप्तमी विभक्तेः बहुवचने उदक्षु इति भवति कथयति उदग्देशे तत्र प्रागपेक्षया भिन्नदेशः भवति नाम उदग्देशः नाम उत्तरदेशविशेषः कश्चन प्राग्नगरस्तु पूर्वदिशि विद्यमानः देशः उदक्षु नाम उत्तरेषु विद्यमानः देशः कथयति उत्तरदेशे मद्रनगरं नाम किञ्चन नगरमस्ति इत्यर्थः कस्य प्राचां मद्रनगरम् उदक्षु इत्यस्य अयम् अर्थः नाम उदक्षु नाम उत्तरदेशे मद्रनगरं किञ्चन नगरं वर्तते उदक्षु नाम उत्तरेषु इत्यर्थः तत्र भवः माद्रनगरः अत्र उत्तरपदं नाम इदं पदं नगरान्तमेव वर्तते समीचीनं तर्हि मद्रनगरे भवः इत्यस्मिन् अर्थे अणप्रत्ययः क्रियते यदि तर्हि उभयपदादिवृद्धिर्न भवति कुतः यतः प्राचान्नगरं नास्ति इदं प्राचान्नगरान्ते इति खलु उक्तं प्राचामिदं नगरं नास्ति इदं तु उदीचान्नगरं वर्तते उदक्षु इदं मद्रनगरं वर्तते तत्र भवः यः सः तु माद्रनगरः इत्येव भवति न तु माद्रनागरः इति अपि अवधानं तत्र अस्माभिः कर्तव्यम् समीचीनम् आम् यदि मद्रनगरं यदि प्राचां नगरं भवति स्म तदा तु अत्रापि उभयपदवृद्धिरेव भवति स्म माद्रनागरः इति परन्तु तथा नात्र भवति समीचीनम् इति एतावान् विषयः एतत् सूत्रगतो भवति इदानीम् अस्मिन्नेव क्रमे नाम उभयपदादिवृद्धिक्रमे एव अग्रिमं सूत्रं तत्र पठ्यते तच्च सूत्रं किं वर्तते अपि च किमर्थम् अत्र सप्तमाध्यायस्य पदादिवृद्धिविधायकम् इमानि सूत्राणि अत्र पठ्यमानानि सन्ति इति चेत् तत्र भवः इत्यनेन कश्चन सम्बन्धः वर्तते तं सम्बन्धम् उपस्थापयन् ग्रन्थकारः इमानि सूत्राणि अत्र सूत्रद्वयमेव अस्ति एतत् सूत्रद्वयम् अत्र पठितवान् अस्ति समीचीनम् अग्रे सूत्रं वर्तते जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् इति सम्यक् सूत्रे द्वे पदे स्तः जङ्गलधेनुवलजान्तस्य इति एकं षष्ठीविभक्तेः एकवचनान्तं भवति इदं पदं प्रथमं द्वितीयं पदं त्रीणि पदानि सन्ति द्वितीयं पदं किं विभाषितम् इति प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति उत्तरम् इत्यपि प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति समीचीनं प्रकृतसूत्रं प्रति हृद्भगसिन्ध्वन्त्वे पूर्वपदस्य चित्यस्मात् सूत्रात् पूर्वपदस्य तद्धितेषु चामादेः इति समग्रमपि सूत्रं मृजेर्वृद्धिः इत्यतः वृद्धिः अचौण्यणिति इति सूत्रं किति च इति सूत्रम् उत्तरपदस्य अङ्गस्य एतच्च सर्वं लभ्यते समीचीनं सूत्रार्थं पश्यामः तदर्थं व्याख्यातारमादौ अनुसरामः किं कथयति जङ्गलधेनुवलजा इत्यन्तस्य इत्यर्थः नाम तत्र विग्रह अपि कर्तव्यः खलु विग्रहः नाम उक्तः जङ्गलञ्च धेनुश्च वलजञ्च जङ्गलधेनुवलजं समाहारद्वन्द्वः भवति जङ्गलधेनुवलजम् अन्ते यस्य तद् जङ्गलधेनुवलजान्तं तस्य जङ्गलधेनुवलजान्तस्य एवं विग्रहः कर्तव्यः सम्यक् अन्यत् पदद्वयं तु समासरहितम् असमस्तं वर्तते भवतु इदानीं पश्यन्तु किं जङ्गलधेनुवलज इत्यन्तस्य इत्यर्थः विग्रहेण अयम् अर्थः लब्धः भवति विग्रहश्च अस्माभिः दृष्ट एव उदाहरणे प्रवेशात् प्राक् मूले सूत्रार्थः यः उक्तः तं पश्यामः
किं कथयति? जङ्गलाद्यन्तस्य आदिशब्देन धेनुशब्दोऽपि वलजशब्दोऽपि ग्राह्यः। एवम् धेनुशब्दः वलजशब्दोऽपि ग्राह्यः। सम्यक्। अतः सूत्रार्थं पश्यन्तु। जङ्गलाद्यन्तस्य अङ्गस्य पूर्वपदस्य अचाम् आदेः अचः वृद्धिः, उत्तरपदस्य तु वा विकल्पेन अस्ति। विभाषितम् उत्तरम् उत्तरम् उत्तरपदस्य अत्र विकल्पः आरब्धः अत्र। नाम पूर्वपदादेः आद्यस्य अचः तु नित्यतया भविष्यति, परन्तु उत्तरपदस्य यः आदिः अच तस्य तु विकल्पेन भविष्यति। विभाषितम् इत्यस्ति खलु सूत्रे, तस्मादयमर्थः आयाति। एवं खलु। उत्तरपदस्य तु वा का वृद्धिः भवति इति अध्याहार्यम्। नाम आद्यस्य आदेः अचः वा उत्तरपदस्य आद्यस्य अचः वा वृद्धिः भवति, पूर्वपदस्य तु नित्यतया। नीति नीति किति च इति सूत्रस्य अर्थः। ततः एतावन्तम् अर्थं विज्ञाय ततः परं तत्र उदाहरणे प्रविशामः। उदाहरणं मूले उक्तं, किं पश्यन्तु। कुरुजङ्गले भवं कौरुजङ्गलम् इति। पश्यन्तु, जङ्गलशब्दः शुद्धसंस्कृतशब्दः। तर्हि कुरुजङ्गले भवः कौरुजङ्गलं कौरुजाङ्गलम् इति रूपद्वयम् अस्माभिः साधनीयं वर्तते। समीचीनं। कुरुजङ्गलशब्दश्च जङ्गलान्तः वर्तते, वयं जानीमः। व्याख्याता कथयति कुरुजङ्गल इति भवमिति शेषः। कुरुजङ्गलादिशब्दाः देशविशेषेषु, नाम कुरुजङ्गलादयः इति शब्दाः ये सन्ति ते देशविशेषार्थे भवन्ति इत्यर्थः। समीचीनम्। एवं तर्हि तत्र कुरुजङ्गल इति सप्तम्यन्तात् तत्र भवः इत्यस्मिन् अर्थे औत्सर्गिकः अणप्रत्ययः भवति। कुरुजङ्गल अण तद्धितेषु जामादेः इत्यनेन आदिवृद्धिरेव प्राप्यमाणा आसीत्, नाम पूर्वपदादिवृद्धिरेव प्राप्यमाणा आसीत्, परन्तु प्रकृतसूत्रेण जङ्गलधेनु वलजान्तस्य विभाषितमुत्तरमित्यनेन नाम पूर्वपदस्य वृद्धिस्तु भवति, उत्तरपदस्य वा वृद्धिः, नाम विकल्पेन वृद्धिर्भवति इति उक्तम्। अतः यस्मिन् पक्षे उत्तरपदस्य वृद्धिर्न भवति तत्र तु कौरुजङ्गलम् इति रूपं सिद्धं भवति। यत्र उत्तरपदस्यापि वृद्धिर्भवति, उत्तरपदादेरपि वृद्धिः भवति, तत्र कौरुजाङ्गलम् इति रूपं भवति। एवं खलु। कौरुजाङ्गल अथवा कौरुजङ्गल अण इत्यवस्थायां तदेव अग्रिमां प्रक्रियां भवन्तः जानन्ति एव। यस्य चैतन्येन अकारलोपः भवति कौरुजाङ्गल सु अं कौरुजाङ्गलं यत्र वृद्धिर्न भवति उत्तरपदादेः तत्र कौरुजङ्गलम् इति रूपं सिद्धं भवति। समीचीनम्। अपरं शब्दं पश्यन्तु सूत्रे। धेनु इति शब्दः भवति। अतः धेन्वन्तम् उदाहरणम् इदानीं पश्यामः अग्रे। तदुक्तं वैश्वधेनवं वैश्वधैनवम् इति रूपद्वयं। कथं विग्रहः तर्हि? विश्वधेन्वां भवम् एवं रीत्या विग्रहः कर्तव्यः। विश्वधेनु, धेनुशब्दः स्त्रीलिङ्गे नगरवाचकः। विश्वधेन्वां भवः अथवा भवम्। तर्हि विश्वधेनु इति शब्दात् तत्र भवः इत्यनेन औत्सर्गिकः अण। विश्वधेनु अण आदिवृद्धिः उत्तरपदादिवृद्धिश्च। सम्यक्। उत्तरपदादिवृद्धिः यस्मिन् पक्षे न भवति तत्र रूपं वैश्वधेनवम् इति। एवं खलु। पूर्वपदं किं? विश्व, उत्तरपदं किं? धेनु। वैश्व इत्यत्र तु निश्चयेन भविष्यति इकारस्य ऐ इति, परन्तु उत्तरपदस्य तु विकल्पेन भविष्यति। अतः एकस्मिन् पक्षे विश्वधेनवम् इति, अपरत्र तु वैश्वधैनवम् इति रूपम् अपि सिद्धं भवति। समीचीनम्।
तृतीयः शब्दः दृश्यते, वलजशब्दः सूत्रे। इदानीं वलजान्तस्य उदाहरणं द्रष्टव्यं। किमुक्तं मूले? सौवर्णवलजं, सौवर्णवालजं। तर्हि कथं विग्रहः? नाम देशविशेषस्य नाम अस्ति इदमपि, किं सुवर्णवलजं। तर्हि कथं विग्रहः इति चेत् सुवर्णवलजे भवम्, एवं रीत्या विग्रहः। तर्हि सुवर्णवलज इति शब्दात् तत्र अणप्रत्ययः अणि सति तदेव पूर्वपदादिवृद्धिः, उत्तरपदादिवृद्धिस्तु विकल्पेन। यस्मिन् पक्षे उत्तरपदादिवृद्धिर्न भवति तत्र तु उदाहरणं सौवर्णवलजम् इति। यस्मिन् पक्षे उत्तरपदादिवृद्धिरपि भवति, पूर्वपदादिवृद्धिस्तु भवत्येव, तत्र सौवर्णवालजम् इति रूपं भवति इत्यर्थः। समीचीनम्। अतः एतावन्ति अत्र उदाहरणानि भवन्ति। अयं च विशेषः अस्माभिः दृष्टः यत् उत्तरपदस्य विकल्पेन वृद्धिः अत्र भवति इति। सम्यक्। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। इदानीं सप्तमाध्यायात् पुनः ग्रन्थकारः प्रकृताध्यायं प्रति आगच्छन् अस्ति, चतुर्थाध्यायं प्रति, चतुर्थाध्यायस्य तृतीयं सूत्रं प्रति आगच्छन् अस्ति। सूत्रं भवति एवं: धृतिकुक्षिकलशिवस्त्यस्त्यहेर्ढञ् इति। समीचीनम्। पदपरिचयमादौ प्राप्नुमः। धृतिकुक्षिकलशिवस्त्यस्त्यहेः इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। ढञ् इति प्रथमान्तं भवति। सम्यक्। तत्र विग्रहः ज्ञेयः। धृतिश्च कुक्षिश्च कलशिश्च वस्तिश्च अस्तिश्च अहिश्च। धृतिकुक्षिकलशिवस्त्यस्त्यहिः, तस्मात् धृतिकुक्षिकलशिवस्त्यस्त्यहेः इति। समाहारद्वन्द्वः प्रकृते वर्तते, परन्तु समाहारद्वन्द्वे अपि नपुंसकत्वं न श्रूयते, पुंलिङ्गत्वं श्रूयते। यतः नपुंसकलिङ्गं यदि स्यात् तर्हि तु धृतिकुक्षिकलशिवस्त्यस्त्यहिनः वारिणः, वारी शब्दवत् रूपं स्यात्। परन्तु समाहारे अपि पुंस्त्वम् अत्र प्रयुक्तं, तस्य साधुत्वं सौत्रत्वात् एव वक्तव्यम्। सम्यक्। तर्हि अयं तु विग्रहः। किं किम् अनुवर्तते? तत्र भवः, प्रत्ययः, परश्च, ज्ञाप्रातिपदिकात् तथिताः, समर्थानां प्रथमाद्वा, शेषे इति एतावन्तः अत्र अनुवृत्ताः भवन्ति। नाम एते अधिकाराः अथवा सूत्राणि अत्र आयान्ति। इदानीं सूत्रार्थं प्रति गन्तव्यं। मूले सूत्रार्थो नैव उक्तः, अस्माभिः कर्तव्यः। तदर्थं व्याख्याता किं कथयति तदादौ पश्यामः। कथयति भव इत्यर्थे, नाम तत्र भवः इत्यर्थे धृति कुक्षि कलशि वस्ति अस्ति अहि इत्येभ्यः, नाम एतेभ्यः सप्तम्यन्तेभ्यः इति शेषः कः भवति? नाम एतेभ्यः तत्र भव इत्यस्मिन् अर्थे ढञ् इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। सूत्रार्थः ज्ञातः। इदानीम् एकशः उदाहरणानि साधनीयानि। सम्यक्। तत्र प्रथमम् उदाहरणं मूले प्रदत्तं। किं? दार्तेयम्। तत्र व्याख्याता कथयति धृतौ भवम् इति।
धृतौ भवम् इत्यस्मिन् अर्थे धृति इति शब्दात् ढञ् इति प्रत्ययः केन धृतिकुक्षी कलशिवस्तिस्त्य हेर्ढञ् इत्यनेन सूत्रेण एवं खलु। अतः धृति ढञ् ढञ् यः ढकारः तस्य ए आदेशो भवति। धृति एया आदिवृद्धिः केन तद्धितेष्वचामादेः ऋवर्णस्य स्थाने आ इति भवति उरुण्डपरः इति रपरः सन्। अतः दा द आर् त् इ दार्ति एया यस्य चैतन्येन इकारलोपः दार्त् एया मेलनेन दार्तेया तदेव अग्रे कथयन् अस्ति ढञ् एयः आदिवृद्धिः रपरत्वं दार्तेयः इति रूपं सिद्धं भवति इत्यर्थः। धृतिशब्दस्य अर्थं कथयति। यतः धृतिशब्दस्य अर्थः यदि आदौ ज्ञातः स्यात् ततः परमेव दार्तेयः इत्यस्य रूपं खलु सिद्धं ज्ञातं भविष्यति। अतः कथयति धृतिश्चर्मभस्त्रिका। धृतिशब्दस्य मशकः इत्यपि अर्थो भवति चर्मणा निर्मिता भस्त्रिका। भस्त्रं नाम तदेव स्यूतविशेषः। चर्मणा निर्मितः स्यूतविशेषः एव भस्त्रिका इत्युच्यते। अतः चर्मभस्त्रिका चर्मणः नाम भस्त्रिका नाम स्यूतविशेषः चर्मणा निर्मिता भस्त्रिका तु धृतिः इत्युच्यते। विशेषार्थज्ञानाय तु कोशोऽपि द्रष्टव्यः भवतु। इति एकम् उदाहरणम्। अपरम् उदाहरणं वर्तते अत्र कौक्षेयं नाम द्वितीयः शब्दः वर्तते खलु कुक्षी इति शब्दः। अतः तस्य उदाहरणं कौक्षेयम् इति मूले दत्तम्। एवं खलु। तर्हि कुक्षौ भवम् इत्यस्मिन् विग्रहे कुक्षिः नाम उदरं। कुक्षी इति सप्तम्यन्तात् धृतिकुक्षी कलशिवस्त्यस्य ढञ् इत्यनेन सूत्रेण ढञ् प्रत्ययः कुक्षी ढञ् एवं खलु। ए आदेशः कुक्षी एय आदिवृद्धिः प्रादिसंज्ञा सुब्लुक् इत्यादिकमपि विधेयम्। अतः कौक्षी एय इकारस्य लोपः केन यस्येति चैतन्येन कौक्ष एय कौक्षेय सुप्रत्ययः सस्य ऋत्विसर्गे सति कौक्षेयः इति रूपं सिद्धं भवति। कथयति व्याख्यातारं पश्यन्तु धूमादित्वात् मुञ् प्राप्ते ढञ् नाम धूमादिगणे अपि अयं कुक्षिशब्दः पठितः तत्र पाठस्य भिन्नं प्रयोजनम् अथवा रूपान्तरलाभः। प्रकृते तु तं ढयं प्रबाध्य तं वूयं नाम धूमादिगणे पठितत्वात् वूयं प्राप्तः भवति। अतः तं वूयं प्रबाध्य प्रकृते ढञेव भवति इत्यर्थः। समीचीनम्। अतः कौक्षेयम् इति रूपं सिद्धं भवति। कः अग्रिमः शब्दः सूत्रे इति चेत् कलशि इति। तत्र कलशिर्घट इति मूले पश्यन्तु किमुच्यते। कलशिः घटः घटस्य नामान्तरं भवति किं कलशिः इति। तत्र उच्यते कलशिः इति प्रायः पुल्लिङ्गे एव स्यात्। कस्मिन् लिङ्गे सकृत्कोशं पश्यामि। कलशिः कदाचित् लिङ्गान्तरे वा अथवा उभयलिङ्गत्वं तु नास्ति वा इति। कलशिः स्त्रीलिङ्गे अस्ति। कलं शरीरमालिन्यं श्यति नाशयति इति शब्दकल्पद्रुमे स्त्रीलिङ्गे दृश्यते कलशि इति शब्दः। अस्तु घटार्थे स्त्रीलिङ्गे कलशब्दः भवितुमर्हति क्लेशो नास्ति तत्र। यथा शब्दानां स्वकीयं स्वकीयं लिङ्गं भवति समाने अर्थे अपि लिङ्गान्तरं दृश्यते। कथयति किं व्याख्याता कलशिर्मथनपात्रम्
इत्यमरव्याख्यातारः दद्मः मथनं खलु कुर्मः तस्य मथनस्य पात्रं यद्भवति तत् कलशिः इत्युच्यते। नाम अमरकोशस्य व्याख्यातारः केचन कथयन्ति, प्रायः भानुदीक्षितादयः कथयन्ति वा इति भाति, द्रष्टव्यं। रामाश्रमी व्याख्या द्रष्टव्या बहु। अग्रे तर्हि उदाहरणं किं साधनीयं? कालशेयम् इति। तर्हि कथं विग्रहः इति चेत् तत्र कलश्यां भव इत्येव खलु विग्रहः कर्तव्यः। यदि स्त्रीलिङ्गे अयं शब्दः तर्हि कलश्यां भवः इति विग्रहः कर्तव्यः। कलशौ भवः इत्यपि भवितुम् अर्हति। यथा मतौ मत्यां यथा उभयविधरूपं भवति, पठिष्यामः अचिरेण एकारान्तेषु स्त्रीलिङ्गेषु। तद्वत् अत्रापि कलशौ भवः, कलशौ भवं, कलश्यां भवम् इति वक्तुं शक्यते। अस्तु, कलशी इति सप्तम्यन्तात् धृतिकुक्षि कलशिवस्त्यस्य हेर्णित्यनेन सूत्रेण ढञ् प्रत्ययः। कलशि ढ ए आदेशः, कलशि एय, एवं खलु। आदिवृद्धिः कालशी एय, इकारलोपः कालश एय, कालशेय, सु अं पूर्वरूपादिकं विधाय कालशेयम् इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रिमः शब्दः द्रष्टव्यः। अग्रिमं च रूपं भवति, मूले तं रूपं नोक्तवान् एव, कलशी यावदेव रूपम् उक्तवान् अस्ति। सूत्रे तु वस्ति इति शब्दः, अपि च अस्ति, अपि च अहि, एते त्रयः शब्दाः इतोपि अवशिष्टाः वर्तन्ते। तद्विषये व्याख्याता कथयन् अस्ति, मूले तु अविशेषान् नोक्तं स्यात्। अस्तु, कथयति वस्तिर्नाभेरधो द्वयोः इत्यमरः। नाभेः अधः विद्यमानः यः भागः भवति, नाभिभागादारभ्य मूत्रेन्द्रियादुपरि यः भागः भवति सः भागः उच्यते वस्तिः इति। तत्र भवः वास्तेयः इति। इदमुदाहरणम् अग्रे दीयमानं वर्तते। किमपि नास्ति, वस्ति तत्र वस्तौ भवम् अथवा वस्तौ भवः इत्यादिषु अर्थेषु तत्र वस्ति इति शब्दात् ढञ् प्रत्ययः एतेन सूत्रेण, एवं खलु। धृतिकुक्षि इत्यादिना सूत्रेण वस्ति ढञ्, अन्यत् कार्यं पूर्ववत्। ए आदेशः आदिवृद्धिः इकारलोपः, वास्त एय, वास्तेय। विशेष्यं यदि पुल्लिङ्गे तर्हि वास्तेयः इति रूपं, विशेष्यं यदि नपुंसकलिङ्गे तर्हि वास्तेयम् इति रूपं भवति। व्याख्यात्रा पुल्लिङ्गे एव गृहीतं वर्तते, तत्र भवः वास्तेयः इति। तत्र विद्यमानं किमपि अङ्गं वा रक्तं वा मलं वा किमपि भवितुमर्हति। अस्तु, अग्रिमः शब्दः अस्ति अस्ति इति। सम्यक्। तत्र व्याख्याता कथयति, अस्ति इति विभक्तिप्रतिरूपकम् अव्ययम्। यद्यपि अस् धातोः लटि प्रथमपुरुषे एकवचने अस्ति इति क्रियापदमपि भवति, परन्तु प्रकृते अस्ति इति विभक्तिप्रतिरूपकम् अव्ययं वर्तते। सम्यक्। कथयति सत्तायां धने चेति न्यासकारो हरदत्तश्च इति। नाम सत्तायां भवति, धनार्थे अपि भवति, अस्ति इति अव्ययम् इति कथयति न्यासकारः कः? जिनेन्द्रबुद्धिः। हरदत्तश्च पदमञ्जरीव्याख्यायाः रचयिता। एतौ द्वौ अपि व्याख्यातारौ काशिकायाः प्रसिद्धौ व्याख्यातारौ भवतः। सम्यक्। अस्तु, तर्हि धनम् इति वा अर्थः, सत्ता वा इति अर्थः, यः कोऽपि अर्थः स्वीकृतः तर्हि अस्ति भवः इति विग्रहः कर्तव्यः, अथवा अस्ति भवम् इति विग्रहः कर्तव्यः। कुतः? अस्ति इति अव्ययम् अस्ति, अतः अस्तौ भवः, अस्तौ भवम् इति एवं वक्तुं न शक्यते। तद् अव्ययं वर्तते, सप्तम्याम् अपि तत्र अस्ति इत्येव भवति, भेदो नास्ति। धृतिकुक्षि इत्यादिना सूत्रेण ढञ्
ढञ् सति अस्ति ढ ए आदेशः आदिवृद्धिः आस्ति एय इकारलोपः आस्त ए आस्तेय सुप्रत्ययः सस्यरूपविसर्गे सति आस्तेयः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः अग्रिमः अन्तिमश्च शब्दः वर्तते अहिः। अहिः नाम सर्पः। तत्र कथयति व्याख्याता अहिः सर्पः तत्र भवः आहेयः नाम सर्पे यः भवः अथवा सर्पे यद्भवं किं विषम् आहेयं विषम् अथवा सर्पे यत्किमपि पुल्लिङ्गे यद्वर्तते स आहेयः इत्यपि भवितुमर्हति। अहि शब्दात् धृतिकुक्षि इत्यादिना सूत्रेण ढञ् अन्या प्रक्रिया पूर्ववत् एयादेशः आदिवृद्धिः इलोपः आह एय आहेय सुप्रत्ययः सस्यरूपविसर्गे सति आहेयः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति ग्रीवाभ्योञ्च इति। साक्षात् अग्रिममेव सूत्रम् अष्टाध्याय्यां गतसूत्रापेक्षया इदमेव भवति। सूत्रस्य पदच्छेदः द्रष्टव्यः। ग्रीवाभ्यः इति पञ्चमीविभक्तेः बहुवचनान्तं भवति। अण् इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। प्रकृते तत्र भवः इत्यनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा शेषे इति सर्वमपि अनुवर्तते। अपि च धृतिकुक्षि नाम च इति पठितं खलु अत्र तेन चकारेण धृतिकुक्षि कर्षिवस्त्यस्य हेरणे इत्यस्मात् सूत्रात् ढञ् अपि अत्र समुच्चीयते। सम्यक्। तत्र मूले तु तावद् उक्तं किमुक्तं चाढञ् एवं खलु चाढञ् परन्तु सत्यं नाम एतेन सूत्रेण तु अण् खलु विधीयते परन्तु चकारः यः पठितः तच्चकारपाठसामर्थ्यात् गतसूत्रात् ढञपि अत्र लभ्यते इत्यर्थः। सम्यक्। अतः सूत्रार्थः तर्हि कथं कर्तव्यः इति चेत् ग्रीवा इति शब्दात् सप्तम्यन्तात् तत्र भवः इत्यस्मिन् अर्थे अण् इति प्रत्ययोऽपि भवति ढञ् इति प्रत्ययोऽपि भवति इति अर्थः ग्राह्यः। व्याख्याता किं कथयति तत् पश्यामः। शरीरावयवाच्च इति यतोपवादः नाम अण् कुतः औत्सर्गिकः अण् किं न स्यात् चेत् अस्तु स्यात् परन्तु प्रकृते शरीरावयवाच नाम ग्रीवा अपि शरीरावयवभूता एव किल। अतः शरीरावयवाच्च इत्यनेन ग्रीवा इति शरीरावयववाचकशब्दात् यः यत् प्राप्तः सः ग्रीवाशब्दान् न भवतु अन्यथा ग्रीव्यम् इति अनिष्टः प्रयोगः स्यात्। अतः प्रकृते ग्रीव्यमिति रूपं न ग्रैवेयं ग्रैवम् इति रूपद्वयमेव अपेक्षितं। समीचीनं। तदर्थं सः यत् अत्र बाधितो भवतु एतदर्थम् अयं विशेषेण अणः आरम्भः कृतः वर्तते ढञ् अपि एतेन विधीयते। सम्यक्। अत्र केचन विशेषाः इतोपि वक्तव्याः वर्तन्ते उदाहरणानां च सिद्धिः कर्तव्या वर्तते तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। अतः एतस्य पाठस्य अत्रैव इदानीम् उपसंहरणं मङ्गलं च भवति। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य
त्रयोविंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।